श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्मै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। द्वात्रिंशः सर्गः। द्वात्रिंशः सर्गः। सीतावितर्कः। सीतावितर्कः। ततः शाखान्तरे लीनं। ततः शाखान्तरे लीनं। दृष्ट्वा चलितमानसा। दृष्ट्वा चलितमानसा। ततः शाखान्तरे लीनं। ततः शाखान्तरे लीनं। दृष्ट्वा चलितमानसा। दृष्ट्वा चलितमानसा। वेष्टितार्जुनवस्त्रं तं। वेष्टितार्जुनवस्त्रं तं। विद्युत्सङ्घातिपिङ्गलम्। विद्युत्सङ्घातपिङ्गलम्। वेष्टितार्जुनवस्त्रं तं। वेष्टितार्जुनवस्त्रं तं। विद्युत्सङ्घातपिङ्गलम्। विद्युत्सङ्घातपिङ्गलम्। ततः शाखान्तरे लीनं दृष्ट्वा चलितमानसा वेष्टितार्जुनवस्त्रं तं विद्युत्सङ्घातपिङ्गलम्। सा ददर्श कपिं तत्र। सा ददर्श कपिं तत्र। प्रश्रितं प्रियवादिनम्। प्रश्रितं प्रियवादिनम्। सा ददर्श कपिं तत्र। सा ददर्श कपिं तत्र। प्रश्रितं प्रियवादिनम्। प्रश्रितं प्रियवादिनम्। फुल्लाशोकोत्कराभासम्। फुल्लाशोकोत्कराभासम्। तप्तचामीकरेक्षणम्। तप्तचामीकरेक्षणम्। फुल्लाशोकोत्कराभासम्। फुल्लाशोकोत्कराभासम्। तप्तचामीकरेक्षणम्। तप्तचामीकरेक्षणम्। सा ददर्श कपिं तत्र प्रश्रितं प्रियवादिनम् फुल्लाशोकोत्कराभासम् तप्तचामीकरेक्षणम्। मैथिली चिन्तयामास। मैथिली चिन्तयामास। विस्मयं परमं गता। विस्मयं परमं गता। मैथिली चिन्तयामास। मैथिली चिन्तयामास। विस्मयं परमं गता। विस्मयं परमं गता। अहो भीममिदं रूपम्। अहो भीममिदं रूपम्। वानरस्य दुरासदम्। वानरस्य दुरासदम्। अहो भीममिदं रूपम्। अहो भीममिदं रूपम्। वानरस्य दुरासदम्। वानरस्य दुरासदम्। मैथिली चिन्तयामास विस्मयं परमं गता। अहो भीममिदं रूपम् वानरस्य दुरासदम्। दुर्निरीक्ष्यमिति ज्ञात्वा। दुर्निरीक्ष्यमिति ज्ञात्वा। पुनरेव मुमोहसा। पुनरेव मुमोहसा। दुर्निरीक्ष्यमिति ज्ञात्वा। दुर्निरीक्ष्यमिति ज्ञात्वा। पुनरेव मुमोहसा। पुनरेव मुमोहसा। विललापभृशं सीता। विललापभृशं सीता। करुणं भयमोहिता। करुणं भयमोहिता। विललापभृशं सीता। विललापभृशं सीता। करुणं भयमोहिता। करुणं भयमोहिता। दुर्निरीक्ष्यमिति ज्ञात्वा पुनरेव मुमोहसा। विललापभृशं सीता करुणं भयमोहिता। राम रामेति दुःखार्ता। राम रामेति दुःखार्ता। लक्ष्मणेति च भामिनी। लक्ष्मणेति च भामिनी। राम रामेति दुःखार्ता। राम रामेति दुःखार्ता। लक्ष्मणेति च भामिनी। लक्ष्मणेति च भामिनी। रुरोद बहुधा सीता। रुरोद बहुधा। बहुधा सीता। मन्दं मन्दस्वरा सती। मन्दं मन्दस्वरा सती। रुरोद बहुधा सीता। रुरोद बहुधा सीता। मन्दं मन्दस्वरा सती। मन्दं मन्दस्वरा सती। राम रामेति दुःखार्ता लक्ष्मणेति च भामिनी। रुरोद बहुधा सीता मन्दं मन्दस्वरा सती। सा तं दृष्ट्वा हरिश्रेष्ठं। सा तं दृष्ट्वा हरिश्रेष्ठं। विनीतवदुपस्थितम्। विनीतवदुपस्थितम्। सा तं दृष्ट्वा हरिश्रेष्ठं। सा तं दृष्ट्वा हरिश्रेष्ठं। विनीतवदुपस्थितम्। विनीतवदुपस्थितम्। मैथिली चिन्तयामास। मैथिली चिन्तयामास। स्वप्नोऽयमिति भामिनी। स्वप्नोऽयमिति भामिनी। मैथिली चिन्तयामास। मैथिली चिन्तयामास। स्वप्नोऽयमिति भामिनी। स्वप्नोऽयमिति भामिनी। सा तं दृष्ट्वा हरिश्रेष्ठं विनीतवदुपस्थितम्। मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनी। सा वीक्षमाणा पृथुभुग्नवक्त्रम्। सा वीक्षमाणा पृथुभुग्नवक्त्रम्। सा वीक्षमाणा पृथुभुग्नवक्त्रम्। सा वीक्षमाणा पृथुभुग्नवक्त्रम्। शाखामृगेन्द्रस्य यथोक्तकारम्। शाखामृगेन्द्रस्य यथोक्तकारम्। शाखामृगेन्द्रस्य यथोक्तकारम्। शाखामृगेन्द्रस्य यथोक्तकारम्। ददर्श पिङ्गाधिपतेरमात्यम्। ददर्श पिङ्गाधिपतेरमात्यम्। ददर्श पिङ्गाधिपतेरमात्यम्। ददर्श पिङ्गाधिपतेरमात्यम्। वातात्मजं बुद्धिमतां वरिष्ठम्। वातात्मजं बुद्धिमतां वरिष्ठम्। वातात्मजं बुद्धिमतां वरिष्ठम्। वातात्मजं बुद्धिमतां वरिष्ठम्। सा वीक्षमाणा पृथुभुग्नवक्त्रम् शाखामृगेन्द्रस्य यथोक्तकारम्। ददर्श पिङ्गाधिपतेरमात्यम् वातात्मजं बुद्धिमतां वरिष्ठम्। सा तं समीक्ष्यैव भृशं विसज्ञा। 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 गतासु कल्पेव बभूव सीता। गतासु कल्पेव बभूव सीता। गतासु कल्पेव बभूव सीता। गतासु कल्पेव बभूव सीता। चिरेण संज्ञां प्रतिलभ्य भूयो। चिरेण संज्ञां प्रतिलभ्य भूयो। चिरेण संज्ञां प्रतिलभ्य भूयो। चिरेण संज्ञां प्रतिलभ्य भूयो। विचिन्तयामास विशालनेत्रा। विचिन्तयामास विशालनेत्रा। विचिन्तयामास विशालनेत्रा। विचिन्तयामास विशालनेत्रा। सा तं समीक्ष्यैव भृशं विसज्ञा। गतासु कल्पेव बभूव सीता। चिरेण संज्ञां प्रतिलभ्य भूयो। विचिन्तयामास विशालनेत्रा। स्वप्ने मयायं विकृतोऽद्य दृष्टः। स्वप्ने मयायं विकृतोऽद्य दृष्टः। स्वप्ने मयायं विकृतोऽद्य दृष्टः। स्वप्ने मयायं विकृतोऽद्य दृष्टः। शाखामृगः शास्त्रगणैर्निषिद्धः। शाखामृगः शास्त्रगणैर्निषिद्धः। शाखामृगः शास्त्रगणैर्निषिद्धः। शाखामृगः शास्त्रगणैर्निषिद्धः। स्वस्त्यस्तु रामाय स लक्ष्मणाय। स्वस्त्यस्तु रामाय स लक्ष्मणाय। स्वस्त्यस्तु रामाय स लक्ष्मणाय। स्वस्त्यस्तु रामाय स लक्ष्मणाय। तथा पितुर्मे जनकस्य राज्ञः। तथा पितुर्मे जनकस्य राज्ञः। तथा पितुर्मे जनकस्य राज्ञः। तथा पितुर्मे जनकस्य राज्ञः। स्वप्ने मयायं विकृतोऽद्य दृष्टः। शाखामृगः शास्त्रगणैर्निषिद्धः। स्वस्त्यस्तु रामाय स लक्ष्मणाय। तथा पितुर्मे जनकस्य राज्ञः। स्वप्नोऽपि नायं न हि मेऽस्ति निद्रा। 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 शोकेन दुःखेन च पीडितायाः। शोकेन दुःखेन च पीडितायाः। शोकेन दुःखेन च पीडितायाः। शोकेन दुःखेन च पीडितायाः। सुखं हि मे नास्ति यतोऽस्मि हीना। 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 तेनेन्दुपूर्णप्रतिमाननेन। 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 स्वप्नोऽपि नायं न हि मेऽस्ति निद्रा। शोकेन दुःखेन च पीडितायाः। सुखं हि मे नास्ति यतोऽस्मि हीना। तेनेन्दुपूर्णप्रतिमाननेन। रामेति रामेति सदैव बुद्ध्या। रामेति रामेति सदैव बुद्ध्या। रामेति रामेति सदैव बुद्ध्या। रामेति रामेति सदैव बुद्ध्या। विचिन्त्य वाचा ब्रुवति तमेव। विचिन्त्य वाचा ब्रुवति तमेव। विचिन्त्य वाचा ब्रुवति तमेव। विचिन्त्य वाचा ब्रुवति तमेव। तस्यानुरूपां च कथां तमर्थम्। तस्यानुरूपां च कथां तमर्थम्। तस्यानुरूपां च कथां तमर्थम्। तस्यानुरूपां च कथां तमर्थम्। एवं प्रपश्यामि तथा शृणोमि। एवं प्रपश्यामि तथा शृणोमि। एवं प्रपश्यामि तथा शृणोमि। एवं प्रपश्यामि तथा शृणोमि। रामेति रामेति सदैव बुद्ध्या। विचिन्त्य वाचा ब्रुवति तमेव। तस्यानुरूपां च कथां तमर्थम्। एवं प्रपश्यामि तथा शृणोमि। अहं हि तस्याद्य मनोभवेन। अहं हि तस्याद्य मनोभवेन। अहं हि तस्याद्य मनोभवेन। अहं हि तस्याद्य मनोभवेन। सम्पीडिता तद्गत सर्वभावा। सम्पीडिता तद्गत सर्वभावा। सम्पीडिता तद्गत सर्वभावा। सम्पीडिता तद्गत सर्वभावा। विचिन्तयन्ती सततं तमेव। विचिन्तयन्ती सततं तमेव। विचिन्तयन्ती सततं तमेव। विचिन्तयन्ती सततं तमेव। तथैव पश्यामि यथा शृणोमि। तथैव पश्यामि यथा शृणोमि। तथैव पश्यामि यथा शृणोमि। तथैव पश्यामि यथा शृणोमि। अहं हि तस्याद्य मनोभवेन। सम्पीडिता तद्गत सर्वभावा। विचिन्तयन्ती सततं तमेव। तथैव पश्यामि यथा शृणोमि। मनोरथः स्यादिति चिन्तयामि। मनोरथः स्यादिति चिन्तयामि। मनोरथः स्यादिति चिन्तयामि। मनोरथः स्यादिति चिन्तयामि। तथापि बुद्ध्या च विकर्तयामि। तथापि बुद्ध्या च वितर्कयामि। तथापि बुद्ध्या च वितर्कयामि। तथापि बुद्ध्या च वितर्कयामि। किं कारणं तस्य हि नास्ति रूपम्। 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 सुव्यक्तरूपश्च वदत्ययं माम्। सुव्यक्तरूपश्च वदत्ययं माम्। सुव्यक्तरूपश्च वदत्ययं माम्। सुव्यक्तरूपश्च वदत्ययं माम्। मनोरथः स्यादिति चिन्तयामि। तथापि बुद्ध्या च वितर्कयामि। किं कारणं तस्य हि नास्ति रूपम्। सुव्यक्तरूपश्च वदत्ययं माम्। नमोऽस्तु वाचस्पतये स वज्रिणे। नमोऽस्तु वाचस्पतये स वज्रिणे। नमोऽस्तु वाचस्पतये स वज्रिणे। नमोऽस्तु वाचस्पतये स वज्रिणे। स्वयंभुवे चैव हुताशनाय च। स्वयंभुवे चैव हुताशनाय च। स्वयंभुवे चैव हुताशनाय च। स्वयंभुवे चैव हुताशनाय च। अनेन चोक्तं यदिदं ममाग्रतो। अनेन चोक्तं यदिदं ममाग्रतो। अनेन चोक्तं यदिदं ममाग्रतो। अनेन चोक्तं यदिदं ममाग्रतो। वनौकसा तच्च तथास्तु नान्यथा। वनौकसा तच्च तथास्तु नान्यथा। वनौकसा तच्च तथास्तु नान्यथा। वनौकसा तच्च तथास्तु नान्यथा। नमोऽस्तु वाचस्पतये स वज्रिणे स्वयंभुवे चैव हुताशनाय च। अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च तथास्तु नान्यथा। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सीतावितर्को नाम द्वात्रिंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।